इदञ्च शाब्दम् अत्र वैशेषिकमतम् अनूद्य खण्ड्यते। इदञ्च शाब्दं या अनुमितिः इति भवता उच्यते सा अनुमितिः शाब्दबोधमपि अन्तर्भावयति। पंक्त्यर्थः एवमस्ति। इदञ्च शाब्दं यत् शाब्दज्ञानं वर्तते तत् अस्येदं कार्यं सम्बन्धी एकार्थ समवायि विरोधि चेति लैंगिकम् इति अनुमानलक्षणम् अभिधाय एते शाब्दं व्याख्यातम् इति वदन्तः काश्यपीयाः प्रत्यक्षम् अनुमानञ्च द्वे एव प्रमाणे इति ब्रुवाणाः सौगताश्च अनुमानात् अभिन्नम् इति मन्यन्ते। इदं शाब्दम् अनुमानात् अभिन्नम् इति मन्यन्ते इति अन्वयः। वैशेषिक सूत्रं वर्तते अस्य इदं कारणम् अस्य इदं कार्यं कारणात् कार्यानुमानं संबंधी कारणात् कार्यानुमानं भवति कार्यात् कारणानुमानं भवति सर्वं भवति। मेघोन्नत्या भविष्यति वृष्टिः इति अनुमीयते। तत्र नदीपूराः तत्त्वं सर्वं दृष्ट्वा नद्याः वेगं पूरं च दृष्ट्वा भूता वृष्टिः इति अनुमीयते। संबंधी एकार्थ समवायी सत्तावान् जातेः इत्यत्र एकार्थ समवायी जातिः यत्र समवाय संबंधेन अस्ति तत्रैव समवाय संबंधेन सत्ता वर्तते। विरोधी अपि लिंगं भवति। विरोधी अपि लिंगं भवितुमर्हति। तत्र दृष्टान्तः उक्तः तत्र अहेर्दर्शनेन सर्पः अनुमीयते इति। अहेः क्षन्तव्यम् नकुलस्य दर्शनेन सर्पः अनुमीयते। नकुलस्य दर्शनेन सर्पः अनुमीयते। विरोधी चेति लैंगिकं नाम लिंगं नाम हेतु लैंगिकं नाम अनुमानम् इत्यर्थः। इति अनुमानलक्षणम् अभिधाय एतेन शाब्दं व्याख्यातम् इत्युक्तम्। तेन किं भवति अनुमाने एव काश्यपीयाः काणादाः अनुमाने एव शाब्दबोधम् अन्तर्भावयन्ति। ते वदन्ति प्रत्यक्षम् अनुमानञ्च द्वे एव प्रमाणे इति वदन्ति। सौगताः अपि तथैव वदन्ति। सौगताः अनुमानप्रमाणं स्वीकुर्वन्ति। पूर्वमपि योगाचारमते उक्तं किल स्तम्भादिप्रत्ययाः मिथ्या इति। सौगताः अपि अनुमानं स्वीकुर्वन्ति। तत्र यत्तावत् पदार्थज्ञानं तत् अवगतार्थविषयकत्वात् प्रमाणमेव न भवति इति किं तस्य भेदाभेदपरीक्षया तत्र उच्यते पदार्थज्ञानं। भवान् पदार्थज्ञानस्य विषये विचारयति वा वाक्यार्थज्ञानस्य विषये विचारयति वा? पदार्थज्ञानं तावत् अवगतार्थविषयकं तत्र विचार एव न कर्तव्यः। रामः ग्रामं गच्छति। रामपदात् रामपदार्थस्य ज्ञानं भवति। ग्रामपदात् ग्रामपदार्थस्य ज्ञानं भवति। तत्र तावत् अस्माभिः विचारः एव न कर्तव्यः। अवगतार्थज्ञानं रामः अस्माभिः पूर्वमेव ज्ञातः। ग्रामोऽपि अस्माभिः पूर्वमेव ज्ञातः। एवञ्च अवगतार्थविषयकत्वात् तत्र यत्तावत् पदार्थज्ञानं तत् अवगतार्थविषयत्वात् प्रमाणमेव न भवति इति किं तस्य भेदाभेदविवक्षया भेदाभेदविचारः किमर्थं कर्तव्यः? यत्तु वाक्यार्थज्ञानं भवति किल तत् अगृहीतसम्बन्धैरेव पदार्थैः उपजायमानं न अनुमानशङ्काम् अर्हति। वाक्यार्थज्ञानम् अस्ति। वाक्यार्थज्ञानं तावत् अगृहीतसम्बन्धैरेव पदार्थैः उपजायमानं नानुमानशङ्काम् अर्हति। तर्हि वाक्यार्थज्ञानम् अस्ति किल तत् अगृहीतसम्बन्धैरेव पदार्थानां वाक्यार्थानां च कोऽपि सम्बन्धः नास्ति। सम्बन्धः अस्ति चेदपि सम्बन्धः न गृह्यते। यथा पदस्य पदार्थस्य च सम्बन्धः गृह्यते पदार्थज्ञानं भवति। तद्वत् वाक्यस्य वाक्यार्थस्य सम्बन्धज्ञानं नास्ति। पदार्थानां वाक्यार्थस्य च सम्बन्धः न गृहीतः। अत्र एवं स्वीकर्तुं शक्यते अगृहीतसम्बन्धैरेव पदार्थैः इत्यस्ति किल। पदार्थानाम् अगृहीतसम्बन्धैरेव पदार्थैः इत्यस्य वस्तुतः अगृहीतसम्बन्धः वाक्यस्य वाक्यार्थस्य च यः सम्बन्धः सः सम्बन्धः यैः पुरुषैः
न गृहीतः तैः पुरुषैः पदार्थैः उपजायमानम् इत्यपि व्याख्यानं कर्तुं शक्यते। परन्तु तदपेक्षया सिद्धान्तरीत्या पदार्थाः वाक्यार्थं प्रति कारणं तद्भूतानां क्रियार्थेन समाम्नायः पदार्थाः वाक्यार्थबोधं प्रति कारणम् इति सिद्धान्तः किल। तत्र अगृहीतसम्बन्धैरेव पदार्थैः उपजीयमानं न अनुमानशङ्काम् अर्हति अनुमानशङ्कां न अर्हति। न हि सर्वैः वाक्यैः वाक्यार्थविशेषैः सम्बन्धग्रहणमस्ति। तत्र वदति सर्वैः वाक्यार्थविशेषैः सम्बन्धग्रहणमस्ति। बहवः वाक्यार्थाः सन्ति। रामः ग्रामं गच्छति, रामः ग्रामे तिष्ठति, रामः ग्रामात् आगतः, अनन्तरं कृष्णः ग्रामं गच्छति। बहूनि वाक्यानि सन्ति। तत्र न हि सर्वैः वाक्यार्थविशेषैः सम्बन्धग्रहणमस्ति। सर्वैः वाक्यार्थविशेषैः सम्बन्धग्रहणं न ह्यस्ति। न च सम्भवति अनन्तैः सम्बन्धग्रहणम्। अनन्तैः वाक्यार्थैः सह सम्बन्धग्रहणं तु न सम्भवति। ये वाक्यार्थाः सन्ति तैः वाक्यार्थैः सह सम्बन्धः ग्रहीतुं न शक्यते। आचार्य एवमुच्यते वा पदपदार्थे सम्बन्धम् अगृहीत्वा पदार्थज्ञानं न भवति। तद्वत् पदार्थ वाक्यवाक्यार्थयोः सम्बन्धग्रहणं नापेक्षते न शक्यते च। तत् अन्यत्र वक्ष्यति। अत्र तु किं वदति पदार्थाः ज्ञाताः पदार्थैः वाक्यार्थज्ञानं जायते पदार्थैः वाक्यार्थज्ञानं जायते इति एतेषां सिद्धान्तः। तत्र पदार्थानां वाक्यार्थेन साकं सम्बन्धः न गृहीतः इत्येव अत्र उच्यते। सम्बन्धः ग्रहीतोऽपि न शक्यते। कुतः बहवः पदार्थाः सन्ति। पदार्थानां वाक्यार्थज्ञानं प्रति सम्बन्धः न गृहीतः सम्बन्धः नास्ति। बहवः पदार्थाः सन्ति परन्तु वाक्यार्थास्तु एतदपेक्षया अधिकतराः सन्ति। न च सम्भवति अनन्तैः सम्बन्धग्रहणम्। अत्यन्त अपूर्वोऽपि वाक्यार्थविशेषः पदार्थैः अवगम्यते। पश्यतु, अत्यन्त अपूर्वः वाक्यार्थविशेषः पदार्थे अवगम्यते। कश्चन पुरुषः पदार्थान् जानाति, अत्यन्त अपूर्वः वाक्यार्थः तेन अवगम्यते। कथम् इति चेत् पदार्थान् जानाति, तान्येव पदानि प्रयुज्य नूतनविषयं कश्चन प्रतिपादयति। इदानीम् अस्माभिः उच्यमानः कदाचित् नूतनाः विषयाः भवन्ति चेदपि पदार्थः अस्माभिः ज्ञाता एव। अन्यथा वाक्यार्थज्ञानं कथं भवति अस्माभिः। दूरदेशवार्तासु इति सर्वजनीनमेतत्। दूरदेशवार्तासु इति दूरदेशवार्ता नाम दूरदेशे कश्चन विषयः भवति इति वार्ता वर्तते। नूतनविषयः अत्यन्त अपूर्वः। अत्र तदेव वदति वाक्यश्रवणानन्तरमेव हि आप्त अनाप्त ज्ञान अनपेक्षैरेव पदार्थैः वाक्यार्थः अवगम्यते। वाक्यं शृणोति, इदं वाक्यम् आप्तेन उच्चरितं वा अनाप्तेन उच्चरितं वा इति अस्य निश्चयः नास्ति। नापेक्षते। पदार्थः वाक्यार्थम् अवगमयन्ति। अत्यंत अदृष्टपुरुष प्रणीतेऽपि वाक्ये अवगते तु वाक्यार्थे सति वाक्यार्थे सत्यासत्यत्व संशये प्रणेतुः आप्तत्व अवगमे सति सत्यत्वम् अनिमीयमानं न वाक्यार्थ अवगतेः आप्तत्व अवधारण अनपेक्ष जन्मनः अनुमानत्वम् आपादयति। तत्र एते सर्वे किं वदन्ति, शाब्दबोधः अपेक्षितश्चेत् वाक्यार्थज्ञानम् अपेक्षितं चेत् प्रथमतः वक्तुः आप्तत्वं ज्ञातव्यं। स्वारस्यं वदामि, वक्तुः आप्तत्वं ज्ञातव्यम्। आप्तत्वज्ञाने सत्येव शाब्दवाक्यार्थबोधः भवति। तत्र वयं वदामः आप्तत्वज्ञानम् अपेक्षितं चेत् तेन वाक्यार्थज्ञानस्य तत्र अनुमानरूपत्वं कथं भवति। वाक्यार्थज्ञानम् अपेक्षितं चेत् आप्तत्वज्ञानम् अपेक्षितम् इति स्वीक्रियताम्। तेन वाक्यार्थज्ञानम् अनुमितिरूपं कथं भवति इति प्रश्नः उपपादयामि। इदानीं कश्चन वदति नद्यास्तीरे पञ्चफलानि सन्ति इति वदति। इदं वाक्यं श्रूयते। शाब्दबोधः यावत् पर्यन्तम् आप्तेन इदम् उच्चरितम् इति न ज्ञायते
तावत्पर्यन्तं शाब्दबोधः न जायते। तद् इतरेषाम् अभिप्रायः आप्तत्वज्ञानम् अपेक्षितम्। अस्तु, आप्तत्वज्ञानम् अपेक्षितम् इति हेतोरेव कथम् अनुमाने अन्तर्भावः इति चेत् वक्ता आप्तः इति अनुमानं नाम कीदृशम्? अस्य वक्ता नद्यास्तीरे पञ्चफलानि सन्ति इति एतद्विषये आप्तः इति ज्ञातव्यम्। एतद्विषये आप्तः इत्यस्य कोऽर्थः? एतद्विषयक ज्ञानपूर्वकम् अयं वदति। सामान्यतः आप्तत्वज्ञानं किमपि न कुर्यात्, अयं महान् प्रामाणिकः स्यात्। एतस्मिन् विषये अनाप्तश्चेत् अयं तु वस्तुतः प्रामाणिकः। परन्तु यद् वाक्यम् इदानीम् उच्चार्यते तस्मिन् विषये आप्तो वा इति ज्ञातव्यम्। अन्यस्मिन् विषये तेन तु बहवः विषयाः पूर्वम् उक्ताः, सत्यमेव तेन उक्तमस्ति, तावता अस्मिन् विषये आप्तत्वं ज्ञातुं न शक्यते। तदर्थं किं कर्तव्यम्? अयं पुरुषः एतदर्थविषयक ज्ञानवान् इति अनुमातव्यम्। तर्हि तदानीम् अनुमाने एव अन्तर्भावः जातः। शाब्दबोधस्य यत् कार्यं, शाब्दबोधेन यत् प्रापणीयं तत् अनुमानेनैव प्रापितम् इति रीत्या तत्र ते अनुमाने अन्तर्भावं वदन्ति। शाब्दबोधस्य पृथक् प्रमाणत्वं नास्ति, आवश्यकता नास्ति एव इति। तत्रैव ग्रन्थकारः वदति, एकं वाक्यम् अत्यन्त अपूर्वार्थविषयकम् उच्यते चेदपि अत्यन्त अदृष्टपुरुषप्रणीतेपि, तत्र वयम् इदानीन्तनकाले दूरदर्शनादिषु नूतनानां वाक्यं शृणुमः, अस्माकं वाक्यार्थज्ञानं न जायते एव। अनाप्तज्ञान अनपेक्षैरेव पदार्थैः वाक्यार्थः अवगम्यते। अत्यन्त अदृष्टपुरुषप्रणीतेपि वाक्यम् अवगतं, तदनन्तरं वाक्यार्थोऽपि अवगतः, तत्र सत्यासत्यत्व संशयः भवति। अयं वाक्यार्थः सत्यो वा न वा इति संशयः भवति। संशये सति प्रणयतुः आप्तत्व अवगमे सति अयं प्रणयता आप्तः इति ज्ञातं चेत् सत्यत्वम् अनुमीयते, वाक्यार्थः सत्यः इति। एवञ्च वाक्यार्थ अवगतेः आप्तत्व अवधारण अनपेक्ष जन्मनः वाक्यार्थ ज्ञानम् आप्तत्व ज्ञानम् अपेक्ष न जायते, वाक्यार्थ ज्ञानं जायते। अनन्तरम् अयम् एवं वदति, इदं सत्यं वा न वा? नद्यास्तीरे पञ्चफलानि सन्ति इति वदति, नद्यास्तीरे पञ्चफलानि वस्तुतः सन्ति वा न वा इति संशयः भवति। तत्र संशये सति अयम् आप्तः इति अनन्तरं निश्चीयते, अनन्तरं प्रामाण्यनिश्चयः भवतु नाम। परन्तु प्रथमतः ज्ञानं जातमेव किल, प्रथमतः ज्ञानं जातमेव, ज्ञानं न जातमिति न। तस्मात् प्रमाणान्तरमेव लोके शाब्दमिति अपौरुषेयस्यापि वेदस्य सिद्धं प्रामाण्यम्। एकदेशिनां तु लोकवचसाम् अनुमानत्वम् अङ्गीकुर्वताम्। एकदेशिनः नाम एते प्राभाकराः, ते लोकवचसाम् अनुमानत्वं ते अङ्गीकुर्वन्ति। यथा वेदप्रामाण्यं न सिद्ध्यति तथा उक्तम् इति पूर्वमेव उक्तं किल। तत्र लोकवचसाम् अनुमानत्वमेव अङ्गीकृतं तैः, वेदस्यैव पृथक् प्रामाण्यं स्वीकृतं प्राभाकरैः। लोकवचसां तावत् प्रामाण्यमे अनुवादरूपत्वमेव इत्युक्तं किल। तेषां मते तेषां मते किं भवति, अनुमानत्वम् अङ्गीकुर्वतां यथा वेदप्रामाण्यं न सिद्ध्यति, तेषां मते वेदप्रामाण्यमेव न सिद्ध्यति इति पूर्वमुक्तं। तत्र पूर्वस्मिन्नपि पङ्क्तौ, पूर्वस्यामपि पङ्क्तौ शब्दस्य स्वाभाविकमेव अप्रामाण्यं सा इति वेदाप्रामाण्यं स्यात् इत्युक्तं। वेदाप्रामाण्यं स्यात् इति न केवलम् अत्र पूर्वम् अत्र नोक्तमिदं, पूर्वं तत्र अनुभूतिः प्रमाणम् इति लक्षणस्य कथनकाले अनुभूतिः प्रमाणम् इति लक्षणम् उक्तं किल। तत्र कथनकाले इदम् उक्तमस्ति, तत्र अनुभूतिः प्रमाणम्
इति पूर्वम् उक्तं, प्राभाकरेण उक्तम् इति। तत्र इदम् उक्तमस्ति, लोकवचसाम् अनुमानत्वं तस्मात् प्रमाणान्तरमेव लोके शाब्दमिति अपौरुषेयस्यापि वेदस्य सिद्धं प्रामाण्यम्। एकदेशिनां तु लोकवचसाम् अनुमानत्वम् अङ्गीकुर्वतां यथा वेदप्रामाण्यं न सिद्ध्यति तथा उक्तमिति। लोके यथा शब्दानां प्रामाण्यं नास्ति, वेदेपि शब्दानां प्रामाण्यं न भवति। ये एवं विद्वान् पौर्णमासी यजते इत्यादि वाक्यानाम् अप्रामाण्यं स्यात् इति लिखितं पूर्वं। सोऽपि वेदः किल, वेदस्य अप्रामाण्यं जायते इति। इदानीम् उपमानं निरूप्यते, अनुमानं निरूपितम्, अनन्तरं शब्दः निरूपितः, इदानीम् उपमानं निरूप्यते। एतेषां मते उपमानस्वरूपमेव भिन्नं वर्तते। उपमानमपि सादृश्यम् असन्निकृष्टेऽर्थे बुद्धिम् उत्पादयति। उपमानं नाम सादृश्यम्, असन्निकृष्टे अर्थे बुद्धिम् उत्पादयति। यथा गवयदर्शनं गोस्मरणस्य इति, गवयदर्शनं गोस्मरणस्य इति भाष्यम्। पूर्वदृष्टे स्मर्यमाणे अर्थे दृश्यमानार्थ सादृश्यं सादृश्यज्ञानम् उपमानम्। गोसदृशः गवयः इत्यस्ति किल, गोसदृशः गवयः इत्यत्र उपमितिः का ज्ञायते? पूर्वदृष्टे स्मर्यमाणे अर्थे। अस्मदीय गवी पूर्वदृष्टे स्मर्यमाणे दृश्यमानार्थ गवय सादृश्यम् उपमितेर्विषयः। एतत् सदृशी मदीया गौः इति उपमितेराकारः। नैयायिकमते गवयः गवयपदवाच्यः इति उपमितेराकारः। मीमांसकमते एतत् सदृशी मदीया गौः, उपमानमपि सादृश्यम्, उपमानं नाम सादृश्यम्, असन्निकृष्टेऽर्थे बुद्धिम् उत्पादयति। असन्निकृष्ट इति तु सर्वत्र अनुवर्तते, अनुमाने शाब्दबोधे अत्रापि। यथा गवयदर्शनं, गवयं कश्चन पश्यति, गोस्मरणस्य गवयदर्शनं गोः विषये उपमानं भवति इति। कथं? पूर्वदृष्टे गोस्मरणस्य इति पर्यन्तं वाक्यं, गोस्मरणस्य इत्यस्ति किल, गोस्मरणस्य यथा गवयदर्शनं गोस्मरणस्य एतावत् पर्यन्तं भाष्यग्रन्थः। यथा गवयदर्शनं गोस्मरणस्य इति भाष्यवचनं, तस्य अर्थः इदानीम् अत्र उच्यते। यासौ अस्माभिः नगरे दृष्टा गौः, या असौ अस्माभिः नगरे दृष्टा गौः सा अनेन गवयेन सदृशी इति। एतत् सदृशी मदीया गौः इत्यस्य विवरणं। या असौ अस्माभिः नगरे दृष्टा गौः सा अनेन गवयेन सदृशी इति। किं पुनः सादृश्यम् इति। अत्र गोस्मरणस्य इत्यस्ति किल, गवयदर्शनं गोस्मरणस्य इति भाष्यं वर्तते। स्मरणस्य किं भवति? गोस्मरणस्य बुद्धिम् उत्पादयति इत्यर्थो वा, गोः बुद्धिम् उत्पादयति इत्यर्थो वा? गोः किल बुद्धिम् उत्पादयति, गवयदर्शनं गोस्मरणस्य इति किमर्थम् उक्तम् इति चेत्, तत्र गोसदृशः गवयः इति वाक्यम् उपमानम् इति वक्तुं न शक्यते। गोसदृशः गवयः इति वाक्यम् उपमानं चेत् शाब्दबोधे पर्यवसानं भविष्यति। वाक्यं चेत् वाक्यार्थज्ञानं किल जनयति। अतः न्यायमते उक्तरीत्या गोसदृशो गवयः इति आतिदेशवाक्यं श्रुतं। ग्रामीणः गोसदृशो गवयः इति ग्रामीणेन अतिदेशवाक्यं श्रुतं। कश्चित् आरण्यकपुरुषः ग्रामम् आगत्य गोसदृशो गवयः इति वदति। तद्वाक्यम् अयं श्रुतवान्, श्रुत्वा वनं प्रति गतवान्। तत्र गवयं पश्यति, गवयं दृष्ट्वा अयं गवयः इति तस्य
गोसादृश्य विशिष्ट ज्ञानं यद्भवति अयं सः गवयः इति गोसादृश्य विशिष्ट ज्ञानं गवये यद्भवति तद् उपमान प्रमाणं तेन गवयः गवयपदवाच्यः इति उपमितिः भवति इति नैयायिकाः वदन्ति। इदमपि अयुक्तं। तत्र हि आप्तोपदेश तत्र वदति आप्तोपदेशः वर्तते। अतिदेशवाक्यार्थ स्मरण सहकृत अतिदेशवाक्यार्थ स्मरणं भवति तस्य तत्र गतवान् वो तेन उक्तं किल इति अतिदेशवाक्यार्थ स्मरण विशिष्ट इन्द्रियं तत्र वर्तते इति कृत्वा प्रत्यक्षे अंतर्भावः कर्तुं शक्यते। अतः गवयदर्शन यथा गवयदर्शनं गोस्मरणस्य इति उदाहरणं भाष्यकारेण उक्तम्। अस्य आशयः गवी पूर्वदृष्टायां सत्यां स्मर्यमाणायाञ्च वने गवयदर्शनाद् एतत् सदृशः गौरिति यद्विज्ञानं तत् उपमानम् इत्यर्थः। पश्यन्तु व्याख्याता सम्यक् लिखितवान्। उपमानम् इति शब्दः उपमिति परः। उपमानं नाम किम् इति चेत् उपमानमपि सादृश्यम् असन्निकृष्टेऽर्थे बुद्धिम् उत्पादयति। नाम सादृश्य विषयकं ज्ञानं सादृश्यम् उत्पादयति इति। तत्र तु उपमान शब्दः प्रमाणपरः। यथा गवयदर्शनं गोस्मरणस्य इत्यत्र तदुपरि उक्तं पूर्वदृष्टे स्मर्यमाणेऽर्थे दृश्यमानार्थ सादृश्य ज्ञानम् उपमानम् इति शास्त्रदीपिकायाम् उपमान शब्दः उक्तः किल। तत्र उपमान शब्दः उपमिति परः। तत्र प्रत्यक्षेण गौः दृष्टा पूर्व सा च स्मर्यते गवयदर्शनं गोस्मरणस्य इति पंक्तिरस्ति किल। गवयदर्शनं गां स्मारयति गवयदर्शनं गां स्मारयति इत्येव भाष्यकारेण अत्र उक्तं। गवयम् अयं पश्यति चेत् किं भवति गोः स्मरणं भवति। गवयम् अयं पश्यति चेत् गोः स्मरणं भवति। अवगतं वा। तदेव अत्र गवयदर्शनं गोस्मरणस्य हेतुः इत्यर्थः। गोस्मरणे सति दृश्यमानार्थ सादृश्य ज्ञानं भवति। दृश्यमानार्थः गवयः तत् सादृश्य ज्ञानं गवि भवति। ये तत् सदृशी मदीया गौः इति। अत्र किं नाम सादृश्यम् इति प्रश्नः ग्रन्थकारैः। सादृश्य विषये महान् विचारः क्रियते। अर्थांतर योगिभिः संबंधि सामान्यैः अर्थांतरस्य तादृश योगः सादृश्यम्। किं नाम सादृश्यम् इति चेत् अर्थांतर योगिभिः संबंधि सामान्यैः अर्थांतरस्य तादृश योगः सादृश्यम्। उदाहरणं भवति गोजाति योगिभिः कर्णाद्यवयव सामान्यैः गवयजातेर्योगः। तत्र गोत्व जातिः गवी वर्तते। अर्थांतर योगिभिः गोजाति योगिभिः गोत्व जाति मद्भिः संबंधी सामान्यैः इत्यस्य कर्णादि अवयव सामान्यैः गोत्वं यत्र वर्तते तत्र कर्णौ शृंगे सास्ना एतत् सर्वं वर्तते। कर्णाद्यवयव सामान्यं गोत्व जाति युक्तम् अस्ति। तत्र जाति व्यक्त्योः भेदाभेदः स्वीक्रियते। अनेन अवयवावयविनोः भेदाभेदः स्वीक्रियते। तेन किं भवति गोत्व जातिः यथा गो व्यक्तौ अस्ति यथा अवयवेष्वपि अस्ति इति एतैः उपपादनं क्रियते। खण्डदेवाचार्येण तथा न स्वीकृतम्। एतैः तथा उच्यते। गोजाति योगिभिः नाम गोत्व जाति योगिभिः कर्णाद्य अवयव सामान्यैः गोत्व जाति विशिष्टाः कर्ण शृंगादि अवयवाः ते अवयवाः गवयव जाति युक्ताः अपि वर्तन्ते। गवयत्वम् अन्या जातिः किल। गोज अथवा योगिभिः ते समानाधिकरण इत्यर्थः उच्यते। गोत्व जाति समानाधिकरणैः वा गोत्व जाति आश्रये वर्तमानैः आधेयता संबंधेन वर्तमानैः
कर्णाद्यवयव सामान्यैः गवयवजातेर्योगः नाम गोत्वाश्रये ये अवयवाः सन्ति ते अवयवाः तत्रापि सन्ति। इदमेव गवयस्य गोसादृश्यं गवय संयोगिभिश्च गोः योगः तत्सादृश्यम्। एवं तत्र विपरीततया उच्यते चेत् गवय संयोगिभिः नाम गवयव योगिभिः गवयव संबंधिभिः गोः योगः गवयव संबंधिभिः कर्णाद्यवयवैः गोः योगः। गो सादृश्यं गवये अस्ति, गवय सादृश्यं गवि अस्ति किल। सर्वत्रापि अवयवाः समानाः भवन्ति इत्यर्थः। सामान्यं तच्चिकीर्षा इति सूत्रे उक्तं तथैव वर्तते। अतएव च सामान्य भूयस्तु अल्पत्ववशेन सादृश्य प्रकर्षा प्रकर्षो सुसदृशम् ईषत् सदृशमिति तत्र वदन्ति। अतएव च सामान्य भूयस्तु अल्पत्ववशेन सामान्य भूयस्त्वम् अस्ति इति मन्यताम्। सामान्य भूयस्त्वं नाम अवयवानां सामान्यम् यदि अधिकं भवति तदानीं सादृश्य प्रकर्षः। सामान्यानाम् अल्पत्वम् यदि भवति तर्हि मन्दसदृशम् इति उच्यते, सुसदृशम् ईषत् सदृशम् इति। अतएव च सामान्य भूयस्तु अल्पत्ववशेन सादृश्य प्रकर्ष अप्रकर्षो सुसदृशम् ईषत् सदृशम् इति। ये तु सामान्य योगातिरिक्तम् अन्यदेव तत्त्वं सादृश्यं मन्यन्ते तेषां प्रकर्षाप्रकर्ष भेदः किन्निमित्त इति चिन्तनीयम्। अत्र पश्यतु किं तेन उक्तम् अस्ति इदानीं। तत्र कर्णाद्यवयव सामान्यैः इति शब्दः प्रयुक्तः। तत्र सामान्य शब्दः जातिपरः नास्ति। कर्णाद्यवयवाः समानाः भवन्ति, कर्णाद्यवयवाः समानाः भवन्ति इत्यर्थः। कर्णाद्यवयवाः समानाः भवन्ति इति भवति। तत्र प्रश्नः किम् एतेषु अवयवेषु मध्ये केचन अवयवाः अन्यत्र सन्ति इति उच्यते वा, अथवा एतेषु अवयवेषु या जातिः वर्तते तज्जातिमान् अवयवः अन्यत्रापि अस्ति इत्युच्यते वा। सावधानं द्रष्टव्यं। पंक्तिः एवं वर्तते। कर्णाद्यवयवाः गोजाति योगिनः ते अन्यत्रापि सन्ति इति नोच्यते। गोजाति योगिनः कर्णाद्यवयवाः ते अन्यत्रापि सन्ति इति नोच्यते। किम् उच्यते कर्णाद्यवयव सामान्यैः गवयवजातेर्योगः। सामान्य शब्दः प्रयुक्तः। अतः एवं अर्थवर्णनं कर्तव्यं। यज्जाति विशिष्टाः कर्णाद्यवयवाः गवि सन्ति तज्जाति विशिष्टाः कर्णाद्यवयवाः गवयेऽपि सन्ति। एते एव अवयवाः तत्र न भवितुम् अर्हन्ति किल, तत्र न भवितुम् अर्हन्ति इति। अतएव सामान्य भूयस्तु अल्पत्ववशेन सादृश्य प्रकर्ष अप्रकर्षौ सुसदृशम् ईषत् सदृशम् इति। सादृश्य प्रकर्षः भवति चेत् सुसदृशम् इत्युच्यते। सादृश्य अल्पत्वम् अप्रकर्षः वर्तते चेत् मन्दसदृशम् ईषत् सदृशम् इत्युच्यते। तत्र वदति एतादृश सामान्य योगः एव सादृश्यम् एतदपेक्षया अतिरिक्तं सादृश्यं ये केचित् यदि वदन्ति ते प्रष्टव्याः। तेषां मते कीदृशं सादृश्यम् उच्यते, प्रकर्ष भेदः कथम् उच्यते इति वक्तव्यम् इति। सादृश्य विषये मया सामान्यतः पक्षभेदः उच्यते। नैयायिकास्तावत् सादृश्यं पदार्थान्तरम् इति न वदन्ति। तद्भिन्नत्वे सति तद्गत भूयो धर्मवत्वम् इति वदन्ति। तस्य विवरणं बहु वर्तते। न्यायसूत्रे एव सादृश्य विषये वर्तते। सूत्रकारः अपि सादृश्यं पृथक् पदार्थः इति न वदति, परन्तु सः भूयो धर्मवत्वम् इति तु न स्वीकरोति। प्रसिद्ध साधर्म्यात् इति शब्दः प्रयुक्तः। भवता कथमपि तत्र
भूयो धर्मवत्वं सादृश्यमिति वक्तुं न शक्यते। भूयो धर्माः गवि सन्ति, गोसदृशः गौः इति प्रयोगः भवितुमर्हति वा? गोसदृश नहि भवति गोसदृशो गौरिति प्रत्ययः। यत्किञ्चित् सादृश्यं भवति चेत् गोसदृशः महिषः इति प्रयोगः नास्ति, गोसदृशः महिषः इति प्रयोगः अपि नास्ति। तर्हि किं कर्तव्यम् इति चेत् विवक्षितसादृश्यमेव भवति सर्वत्र। विवक्षितसादृश्यं भवति गोसदृशो गवयः, अत्र विवक्षितधर्ममादाय सादृश्यम् उपपादनीयम् इति ग्रन्थकारः अत्र पश्यतु। इदं नैयायिकमतम्। अन्ये च सादृश्यं पदार्थान्तरमिति वदन्ति प्राभाकराः। सादृश्यं नाम सादृश्यं तावत् तर्कताण्डवेपि सादृश्यविचारः कृतः। तैः जातिपदेन सामान्यपदेन सादृश्यमेव उच्यते। सामान्यं नाम सादृश्यम् इति उच्यते तैः। मीमांसकास्तावत् सादृश्यम् एवं वदन्ति भाट्टाः। तत्र सदृश अवयवयोग्यत्वं समानजातीय अवयवयोग्यत्वं सादृश्यम् इति एते वदन्ति। इदमपि पूर्णं नास्ति लक्षणं। यत्र अवयवाः न सन्ति तत्र किं कुर्मः? सर्वत्र अवयवाः न सन्ति किल? आकाशे, दिशि, आत्मनि, परमाणुषु के सन्ति अवयवाः। अवयव सामान्यम् आदाय सादृश्यं वक्तुं न शक्यते, तत्र अन्या गतिः स्वीकर्तव्या। एवञ्च सादृश्यं तावत् तत्त्वान्तरम् इति न वक्तव्यम् इति एते वदन्ति। न च तत्त्वान्तरत्वे प्रमाणमस्ति इति। न चेदम् उपमानं प्रत्यक्षान्तर्गतम्। इदम् उपमानं प्रत्यक्षान्तर्गतम् इति वक्तुं न शक्यते। अनिन्द्रिय सन्निकृष्टत्वात् नगरस्थस्य गोः। प्रत्यक्षं कथं भवितुमर्हति? नगरस्थः गौः इन्द्रिय सन्निकृष्टः तदानीं नास्ति। न च उपमानम् अगृहीत सम्बन्धस्यापि उपजीयमानं, न च उपमानं न च अनुमानम्। अनुमाने उपमानम् अन्तर्भवति वा इति चेत् व्याप्तिज्ञानं विनापि जायते, अतः इदम् अनुमानेन अन्तर्भवति। एवं किल अनुमीयेत गौः गवयसदृशः गवयसादृश्य प्रतियोगित्वात्। यत् यत्सादृश्य प्रतियोगी तत् तत्सादृश्य अनुयोगी, तत् सदृशं दृष्टं। यथा अयम् अनयोः अन्यतरस्य अन्यतरेणापि इति। गवयः गौः गवयसदृशः। इदानीम् अयं वने अस्ति, वने एवम् अनुमिनोति, गौः गवयसदृशः इति अनुमिनोति। कुतः? गवयसादृश्य प्रतियोगित्वात्। गवयसादृश्य प्रतियोगित्वात् गौः गवयसदृशः गवयसादृश्य प्रतियोगित्वात्। यत्र यत्सादृश्य प्रतियोगित्वम् अस्ति तत्र तत्सादृश्य अनुयोगित्वम् अस्ति। यथा अयम् अनयोः अन्यतरस्य अन्यतरेणापि। यथा अयम् अनयोः, तत्र किं भवति? गौः गवयसदृशः इत्युच्यते किल? यथा अयम् अनयोः अन्यतरस्य अन्यतरेणापि। कथम् अन्वयः? कथं विषयः अयं वर्तते? यथा अयं नाम यथा अयम् अनयोः अन्यतरस्य अन्यतरेणापि, अनयोः वस्तुनोर्मध्ये अन्यतरस्य अन्यतरेणापि यथा अयम् इति वाक्यं समाप्यते। यथा अयम् यथा अयं नाम अयं गौः, अयं गवयः वा भवतु। अनयोः अन्यतरस्य अन्यतरेणापि सदृशः इति। अयम् अनयोः अन्यतरस्य अन्यतरेणापि सदृशः। अनयोः अन्यतरस्य अन्यतरेणापि। यथा अयम् इति अनुमानावयवं न भवति। यथा अयम् अनयोः अन्यतरस्य अन्यतरेणापि इति पङ्क्तिरस्ति। भवती पूर्वम् उक्तमेव मन्यते। यथा अयम् इति समाप्तिः। यथा अयम् इति समाप्तिः। अनन्तरं यथा अयम् इति समाप्तिः। अनन्तरं यथा अयम् अनयोः अन्यतरस्य अन्यतरेणापि सदृशं दृष्टम् इति वा? अन्यतरस्य
अन्यतरस्य इति षष्ठी वर्तते। अनयो अन्यतरस्य अन्यतरेणापि एकक्षणं यद्यत् यत् यत् सादृश्य प्रतियोगी तत् तत् सादृश्य अनियोगी दृष्टम्। यथा अयम् अयं भवति अनयोः अन्यतरस्य अनयोः सादृश्य प्रतियोगी अनियोगिनोः सादृश्य प्रतियोगी अनियोगिनोः अन्यतरस्य अन्यतरेणापि किं दृष्टम् इति अस्ति किल। अन्यतरेणापि अत्र एवं समन्वयः भवतु। यथा अयम् इति वाक्यं यथा अयम् इति समाप्तम्। अनयोः अन्यतरस्य अन्यतरेणापि इदं सादृश्यं दृष्टम्। परन्तु सादृश्यम् इति पूर्वं पदं नास्ति किल, सदृशं दृष्टम्। अन्यतरेणापि अथवा अन्यतरस्य अनयोः अन्यतरस्य सादृश्य प्रतियोगित्व अनियोगित्वयोः अन्यतरस्य अन्यतरेणापि अनुमानं दृष्टम्। यथा अयम् इति वाक्यं समापनीयमेव। सादृश्य प्रतियोगित्व अनियोगित्वयोः अन्यतरस्य अन्यतरेणापि अनुमानं वक्तव्यम् इति। यथा अयं दृष्टं यथा अयम् इति वाक्यं समापनीयम्। अन्यतरेणापि सदृशं दृष्टम् इति वक्तव्यं वा, अथवा यथा अयम् अनयोः अन्यतरस्य अन्यतरेणापि पश्यामः। एवं किल अनिमीयेत गौः गवय सदृशः गो सादृश्य प्रतियोगित्वात्। यद्यत् सादृश्य प्रतियोगी यत् सादृश्य प्रतियोगी तत् तत्सदृशं दृष्टम्। यथा अयम् अनयोः अन्यतरस्य अन्यतरेणापि सदृशं दृष्टम्। अनयोः यथा अयम् अनयोः अन्यतरस्य अन्यतरेणापि सदृशं दृष्टम्। अन्यतरस्य इति यथा अनयोः अन्यतरः अन्यतरेणापि इत्यपि अन्यतरत् इति चेत् समीचीनं भवति। परन्तु अयम् इति वर्तते। किञ्चित् आलोच्य श्वः वदामि। न चेदं युक्तं यौ हि द्वौ अर्थौ मिथः सदृशौ युगपत् न दृष्टवान्। यौ द्वौ अर्थौ मिथः संसृष्टौ युगपत् न दृष्टवान्। एकमेव गाम् उपलभ्य नगरे वने गवयं पश्यति। सोऽपि गाम् गवय सादृश्य विशिष्टाम् उपमिनोत्येव। तस्मात् नानुमानं तत्र व्याप्तिग्रहणम् अपेक्षितं वर्तते। व्याप्तिग्रहणार्थं तु गोद्वयम् अपेक्षितं। यौ हि द्वौ अर्थौ मिथः सदृशौ युगपत् न दृष्टवान्। गवयः गौश्च युगपत् सदृशौ न दृष्टवान्। एका व्यक्तिरेव तेन दृष्टा, गो व्यक्तिः। सः वनं गतः तत्र गां न पश्यति, गवयमेव पश्यति। तत्र मदीया गौः गवय सादृश्य विशिष्टा इति सः उपमिनोति। तत्र अनुमानं कथं भवितुमर्हति? तत्र अनुमानं भवितुं नार्हति। तत्र व्याप्तिज्ञानं तु न भवति किल। तत्र इदम् उक्तमस्ति, भिन्ना अनुमानाद् उपमेयमुक्ता सौर्यादिवाक्यैरसहायि दृष्टं सादृश्यतोऽग्न्यादियुतं कथन्तु प्रत्याययेदिति उपयुज्यते नः। एते श्लोकाः अत्र व्याख्याने उक्ताः अग्रेपि आगच्छन्ति। भिन्नानुमानात् उपमेयमुक्ता सौर्यादिवाक्यैः असहायि दृष्टम् इति। इयम् उपमा अनुमानात् भिन्ना उक्ता। भिन्नानुमानात् उपमा इयम् उक्ता सौर्यादिवाक्यैः असहायि दृष्टम्। सौर्यादिवाक्यस्थले यथा आग्नेयेन इति उच्यते किल, सादृश्यतः सादृश्यतोऽग्न्यादियुतं कथन्तु प्रत्याययेदिति उपयुज्यते नः।
तथा अनन्तरं वदामि अग्रे अग्रे ग्रन्थे वर्तते इदं पश्यामः अत्र अतः अनुमानं चेत् तत्र व्याप्तिग्रहणम् अपेक्षितं व्याप्तिग्रहणं विनापि एकव्यक्तिदर्शनमात्रेण तत्र उपमितिः भवति किल अतः उपमितिः अनुमानेन अन्तर्भवति शाब्दत्वं तु न शक्यमेव शाब्दबोधः इति वक्तुं न शक्यते यतः शब्दात् न जायते यदा वने गतः शब्दं न शृणोति किल अतः प्रमाणान्तरम् इदं प्रसिद्धत्वाच्च न परीक्षितव्यम् इति उच्यते यथा अयम् अनयोः पंक्ति तथैव वर्तते वा तत्र सर्वेषु ग्रन्थेषु यथा अयम् अनयोः अन्यतरस्य अन्यतरेणापि इत्यस्ति किल पंक्तिः तथैव वर्तते वा श्वः वदामि सदृशं दृष्टम् इति अनन्तरं तत्र विरामकृतः अनन्तरं तु यथायम् अनयोः अन्यतरस्य अन्यतरेणापि इति अस्ति सदृशं दृष्टं यथायम् अनयोः अन्यतरस्यापि अन्यतरस्य अन्यतरेणापि सदृशः इति अध्याहतव्यं वा तदा अन्वयो भवति वा अयम् अनयोः अन्यतरस्य अन्यतरस्य इति षष्ठी अन्यतरस्य इति आगच्छति अन्यतरस्य षष्ठी अस्ति अहं श्वः वदामि